भगवद्गीता श्रीगीतामाहात्म्यं। तरोवाच भगवन् परमेशान भक्तिरव्यभिचारिणी प्रारब्धं भुज्यमानस्य कथं भवति हे प्रभो। प्रारब्धं भुज्यमानो हि गीताभ्या शरदस्सता स मुक्तः स सुखी लोके कर्मणा नोपलिप्यते। महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीतल अम्बुवत्। गीताया पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै। सर्वे देवाश्च ऋषयो योगिनः पर्णकाश्च च गोपाला गोपिका वापि नारदोद्धव भाषतैः। सखायो जायते शीघ्रं यत्र गीता प्रवर्तते। यत्र गीता विचारस्य पठनं वर्णनं चरतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव गीता श्रेयकं तिष्ठामि गीता मे चोत्तमं गृहं। गीताज्ञानम् उपासृत्य त्रिलोकान् भालयाम्यहं। गीता मे परमा विद्या ब्रह्मरूपा न संशयः। अर्थमात्राक्षरा नित्या स्वानिर्वाश्च मदात्मिका। चिदानन्देन कृष्णेन प्रोक्ता स्वमुखदोऽर्जुनं वेदत्रयी परानन्दा तत्त्वात् ज्ञानसंयुता। योष्टादश जपो नित्यं नरो निश्चलमानसः ज्ञानसिद्ध्यं च लभते ततो याति परं पदम्। पाठे समग्रे सम्पूर्णे तदोर्थं पाठमाचरेत् तथा गोदानजं पुण्यं लभते नात्र संशयः। त्रिभागं पाठमानस्तु गङ्गास्नानबलं लभेत्। षडंशं जपमानस्तु सोमयागबलं लभेत्। एकध्यायं तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वशेचिरम्। अध्यायं श्लोकपादं वा नित्यं यः पठेत् नरः स याति नरदां यावन्मन्वन्तरं वसुन्धरे। गीताया श्लोकदशकं शब्दपञ्चचतुष्टयं स्तोतीर्णेकं तदर्थं वा श्लोकानां यः पठे नरः चन्द्रलोकमवाप्नोति वर्षाणामायुतं ध्रुवम्। गीतापाठसमायुक्तो मृतो मानुषतां व्रजेत्। गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमां। गीतेत्युच्चारसंयुक्तो म्रियमाणो गतिं लभेत्। गीतार्थश्रवणा आसक्तो महाभावयुतोऽपि वा वैकुण्ठं समाप्नोति विष्णुना सकमोदते। गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि पूरिचक जीवन्मुक्तः स विज्ञेयो देहान्ते परमं पदम्। गीतामाश्रित्य भगवो भूभुजो जनकातयः निर्दूतकल्मषालोके गीता याता परं पदम्। गीताया पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव ह्युदा कृतः। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तद्बलम् अवाप्नोति दुर्लभां गतिमाप्नुयात्। माहात्म्यमेतत् गीताया मया प्रोक्तं सनातनं। गीतान्ते च पठेत्यस्तु यदुक्तं तद्बलं लभेत्। इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम्। अदध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ज्ञानगम्यं वन्दे विष्णुं भवभयकरं सर्वलोकैकनाथं। यब्रह्मवरुणेन्द्र रुद्रमरुत स्तुन्वन्ति दिव्यैस्तवैः वैदेशाङ्गपदग्रामो उपनिषत्यै गायन्ति यं सामकाः। ध्यानावस्थिततत्कदेन मनसा पश्यन्ति यं योगिनो यशान्तं न विदोऽसुरासुरगणा देवया तस्मै नमः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा कचक। श्रीहरिये नमः। श्रीहरिये नमः। श्रीहरिये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरुनाथ महाराज की जय।